अष्टादशः परिच्छेदः प्राणलिङ्गस्थलान्तर्गतनवविधलिङ्गस्थलप्रसङ्गः अथ प्राणलिङ्गस्थलम् अगस्त्य उवाच प्रसादिस्थलसम्बद्धाः स्थल सम्बद्धाः स्थल भेदाः प्रकीर्तिता स्थलभेदाः प्रकीर्तिताः प्राणलिङ्गिस्थलारूढान् प्राणलिङ्गि स्थलारूढान् स्थल वदस्व मे स्थल वदस्व मे श्रीरेणुक उवाच स्थलानां नवकं प्रोक्तम् स्थलानां नवकं प्रोक्तम् प्राण स्थलाश्रितम् प्राणलिङ्गि स्थलाश्रितम् आदावात्मस्थलम् प्रोक्तम् आदावात्मस्थलम् प्रोक्तम् अन्तरात्मस्थलम् ततः अन्तरात्मस्थलं ततः परमात्मस्थलम् पश्चात् परमात्मस्थलम् पश्चात् निर्देहागमसंज्ञकम् निर्देहागमसंज्ञकम् निर्भावागमसंज्ञम् च निर्भावागमसंज्ञं च ततो नष्टागमस्थलम् ततो नष्टागमस्थलम् आदिप्रसादनामाथा आदिप्रसादनामाथा आदिप्रसादना माथा ततोऽप्यन्त्यप्रसादकम् ततोऽप्यन्त्य प्रसादकम् सेव्यप्रसादकं चाथ सेव्यप्रसादकं चाथ शृणु तेषां च लक्षणम् शृणु तेषां च लक्षणम् अथ आत्मस्थलम् जीवभावं परित्यज्य जीवभावं परित्यज्य यदा तत्त्वं विभाव्यते यदा तत्त्वं विभाव्यते गुरोश्च बोधयोगेन गुरोश्च बोधयोगेन तदात्मायं प्रकीर्तितः तदात्मायं प्रकीर्तितः बालाग्रशत भागेन बालाग्रशत सदृशो रुज स्थितः सदृशो हृदय स्थितः अश्नन् कर्म फलम् सर्वम् अश्नन् कर्मफलम् सर्वम् आत्मा स्फुरति दीपवत् आत्मा स्फुरति दीपवत् आत्मापि सर्वभूतानाम् आत्मापि सर्वभूतानाम् अन्तःकरणमाश्रितः अन्तःकरणमाश्रितः अनुभूतो मलासङ्गाद् अनुभूतो मला सङ्गाद् आदि कर्म नियन्त्रितः आदि नियन्त्रितः जपायोगाद्यथा नागः स्फटिकस्य मणेर्भवेत् स्फटिकस्य मणेर्भवेत् तथाहङ्कार सम्बन्धात् तथाहङ्कार सम्बन्धात् आत्मनो देहमानिता मानिता आत्मनोदेह अशरीरोऽपि सर्वत्र अशरीरोऽपि सर्वत्र व्यापकोऽपि निरञ्जनः व्यापकोऽपि निरञ्जनः आत्मा माया शरीरस्थः आत्मा माया शरीरस्थः परिभ्रमति संसृतौ परिभ्रम ति संस्कृतौ आत्मस्वरूप विज्ञानम् आत्मस्वरूप विज्ञानम् देहेन्द्रिय गतः अखण्ड ब्रह्मरूपेण अखण्ड ब्रह्मरूपेण तदात्मप्राप्तिरुच्यते तदात्मप्राप्तिरुच्यते न चास्ति देह सम्बन्धो न चास्ति देह सम्बन्धो निर्देहस्य स्वभावतः निर्देहस्य स्वभावतः अज्ञानकर्मयोगेन अज्ञानकर्मयोगेन देही भवति भुक्तये देहि भवति भुक्तये नासौ देवो न गन्धर्वो नासौ देवो न गन्धर्वो न यक्षो नैव राक्षसः नयक्षो नैव राक्षसः न मनुष्यो न तिर्यक्ष। च न मनुष्यो नतिर्यच्च न च स्थावर विग्रहः न च स्थावर विग्रहः तत्तच्छरीरयोगेन तत्तच्छरीरयोगेन तत्तनाम्ना विराजते तत्तनाम्ना विराजते नानाकर्मविपाकश्च नानाकर्म विपाकश्च नानायोनि समाश्रिताः नानायोनि नानायोगसमापन्ना नानायोगसमापन्ना नानाबुद्धिविचेष्टिता नाना बुद्धिविचेष्टिताः नाना मार्गसमारूढा नाना मार्गसमारूढा नाना सङ्कल्पकारिणः नानासङ्कल्पकारिणः तन्त्राश्च किञ्चि ज्ञाः अस्वतन्त्राश्च किञ्चि ज्ञाः किञ्चित् कर्तृत्व हेतवः किञ्चित् कर्तृत्व हे लीलाभाजनतां लीलाभाजनताम् प्राप्ताः लीलाभाजनताम् प्राप्ताः शिवस्य परमात्मनः शिवस्य परमात्मनः चोदिताः परमेशेन चोदिताः परमेशेन स्वस्वकर्मानुरूपतः स्वस्वकर्मानुरूपतः स्वर्गं वा नरकं वापि स्वर्गं वा नरकं वापि प्राणिनो यान्ति कर्मिणः प्राणिनो यान्ति कर्मिणः पुनः कर्मा पुनः जायन्ते गर्भकोटरात् जायन्ते गर्भकोटरा जातामृताः पुनर्जाताः जातामृताः जाता पुनर्जाताः पुनर्मरणभाजिनः पुनर्मरणभाजिनः भ्रमन्ति घोरसंसारे भ्रमन्ति घोरसंसारे संसारे विश्रान्ति कथया विना विश्रान्तिकथया विना जीवत्वं दुःख सर्वस्वं जीवत् दुःख सर्वस्वं तदिदं अलकल्पितम् तदिदं मलकल्पितम् निरस्यते गुरोर्बोधात् निरस्यते गुरोर्बोधात् ज्ञानशक्तिः प्रकाशते ज्ञानशक्तिः प्रकाशते इति आत्मस्थलम्